भो ढाली। अहो मित्र, स्वागतम्। अत्र उपविश। बहुदिनानन्तरं भवतः दर्शनं जातं। कथमस्ति? कथं जीवनं प्रवर्तते? भवतः कार्याणि सम्यक् सन्ति वा? ईश्वरस्य कृपया सर्वं सम्यक्। अद्य विशेषतः भवता सह किञ्चित् कालं सुखेन वक्तुम् आगतः अस्मि। अत्युत्तमम्। मित्राणां मध्ये एषः समयः पुनः न लभ्यते। उपविश, शनैः शनैः सम्भाषामहे। अद्वैत्य जनाः सर्वे दूरवाणी यन्त्रेषु निमग्नाः। प्रत्यक्ष सम्भाषणस्य आनन्दः शनैः शनैः लुप्यते। सत्यमेव। यदा वयं बालकावस्थां तदा प्रतिदिनं मिलित्वा हास्यपरिहासौ कुर्मः स्म। अधुना तु तादृशसमयः दुर्लभः। कालः परिवर्तते, परन्तु स्नेहः न परिवर्तते। सच्चमित्रः सर्वे हृदये एव वसति। सत्यमुक्तं। धनं मानः च आगच्छन्ति गच्छन्ति च, परन्तु मित्रता जीवनस्य अमूल्यं धनम्। अतः वयं सङ्कल्पं कुर्मः, प्रतिमासम् एकवारं किमपि एकवारं वयं मिलामः, एवं च संस्कृतेन वार्तालापं कुर्मः। अहं तत् पूर्णतया समर्थनं करोमि। संस्कृतभाषया सह मित्रतयाः अपि विकासः भविष्यति। तर्हि अद्यारभ्य एषः अस्माकं नूतनः नियमः। अस्तु, एवमस्तु। ईश्वरः अस्माकं मैत्रीं चिरस्थायिनीं करोतु। जयतु संस्कृतं, जयतु संस्कृतं। मैत्रीं पुनर्मिलामः।